ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामयम्। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुस्तवस्रवन्देश्वराजं ब्रह्मणां ब्रह्मस्वरम् आनश्वन्मनोदिवश्रीरसाधनम् प्रियो गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म श्रीगुरवे नमः। श्रीमन्महागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ देवीं बालिनीं देवास्तां विश्वरूपाभूपनन्दे शानो मन्देशमोद्यन्त्वानरेणुर्वागस्वांश्रेणो अयं मुहूर्तः सूर्यादीनां ग्रहाणाम् अत्यन्तानुकूलो यदा वृद्धिरस्तु। हरिः ओम्। ॐ आचम्य प्रणयं केशवाय स्वाहा। ॐ नारायणे स्वाहा। ॐ माधवाय स्वाहा। तत्त्वपुष्पाय ॐ गोविन्दविष्णवे नमः। ॐ अशोकनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ श्रीवेङ्कटनाथाय नमः। ॐ दामोदराय नमः। ॐ प्रद्युम्नाय नमः। ॐ नैवेद्याय पुरुषोत्तमाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय विश्वब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतभ्यपालकान् एतेषां येन ब्रह्मार्भे ॐ प्राणाय नमः। ॐ भुवः माहं जनां रक्षन्। ॐ सत्यं सर्वैः अद्य विज्ञानं श्रीकृष्णस्य व्यापारदेवता ब्राह्मणहरिहरविश्वासमानव्यापारविचारं विश्वासमुद्रे उत्तरायणे अद्य वासरे सौम्यवासरे शुभवासरे अश्विवासगोत्रस्य भार्गवगोत्रस्य उत्तराषाढा शिवसगोत्रस्य शतकीर्तनकुमारस्य पूजा तदङ्गत्वेन विशालाधनं परिचयं कलशसमुखे विश्वनन्दुवासुदां मूले दत्ते मरुणासुदां मुक्षौ दिवाकरासदिवान्दरां आरोग्येषां ब्रह्मणाम् अङ्गे क्षेदा सर्वेषां वासुदाम् आगर्षे धावतें पवित्रजतें उद्धेरेकतदें ॐ आपो वत्स्वादद्यभोर्भुस्रों गङ्गे शिवने कृष्णे गोदर्शुतें नर्मदेशं वायुलिङ्गेस्मिन् आयां पूजात्वासन् ज्योतिषेकरया तत्त्वज्ञान पूजाभ्यं प्रोक्षं देवं प्रोक्षं आत्मं प्रोक्षं श्रीमन्महादेवताभ्यो नमः। ॐ गणानां त्वां स्वसवं ईश्वराजं ब्रह्मसदां सिंहमस्य साधनं श्रीमन्महागणाधिपतये नमः। ध्यायामि ध्यायामि अवध्यामि पादयोः पादुभ्यामि हस्तभ्यां समर्पयामि। औपचारिक स्नानं समर्पयामि। स्नानानन्तरं पूजयामि। ॐ वस्त्राः पूयमाना गन्धवद्विहन्यः विसर्जमान् श्रीमन्महायुतां स्थापयामि। यज्ञोविदार्थे समर्पयामि। गन्धद्वारान् दर्शयामि च पुष्पान् दक्षिणैके ईश्वरें सर्वभूतात्मे श्रियं श्रीमन्महायुतां श्रीगन्धान् धारयामि। गन्धस्योपनार्थे समर्पयामि। अथ पुष्पाक्षतेश पूजयामि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ लम्बोदराय नमः। ॐ विकटराजाय नमः। ॐ गणाधिपाय नमः। ॐ गणाध्यक्षं नमः। ॐ गजानमुखपुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ वेदम्बाय श्रद्धपुरुषाय नमः। ॐ सर्वसिद्धिप्रदाय ज्ञानकुमार श्रीमन्महागणाधिपतये नमः। नानाविधं परिमलपत्रपुष्पा समर्पयामि। धूपमाग्रापयामि। वनस्पतिवेदिके नानागन्धस्मितं आग्रेतदेवानां कोपोऽयं पृथिवीयतं धूपमाग्रापयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरं कृतारोप्यामि नैवेद्यं ददाति। ॐ भूर्भुवस्वः भर्गं ज्योतियातं कृतमर्पयामि। अमृतमस्मोर्भुष्मतामोस्त्रार्थं उडगण्डनिवेदनं निवेदयामि निवेदयामि निवेदयामि। पुष्पप्रक्षालयामि। पादप्रक्षालयामि। मुखपूजयामि। ताम्बूलपूजयामि। ताम्बूलपूजयामि। अथ मङ्गलनीराजनं ददाति। ॐ पुष्पपुष्पैश्च कर्पूरैः सदा नीराजनया श्रीमन्महायुतात्मानन्दत्वमङ्गलनीराजनं दर्शयामि। रक्षां धारयामि करोमि। हरे नमः पार्वती पुत्रां श्रीमन्महागणाधिपतये नमः। ॐ तत्पुरुषाय वक्रतुण्डाय तन्नो ज्योतिराः। श्रीमन्महागणाधिपतये मन्त्रपुष्पान् नमस्कारं पूजयामि। आत्मप्रदक्षिणं पुनः पूजां च करिष्यामि। पूजयामि। चक्रवाचामराभ्यां दर्शयामि। गीतविष्णुपूजयामि। यस्य सूर्याय नामो पूजा क्रियादिशं नूनं सम्पूर्णं याति सत्यं विस्तम् मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपं यत्कोवितत्वया देवं या देवं हरिको नवता भूतं परं गणेशार्पणं भवन्तो भवन्तु। श्रीमन्महासाधेन शिरसागमस्यां महादेवतां कृत्वा भवन्तो भवन्तु। हरिः ओम्। ॐ विपत्तैवं विशाललोलां लक्ष्मीं सिंहस्वामिनाथं भवानित्यम्। ॐ श्री लक्ष्मणयोगाभ्यां नमः। ॐ नाथसिंहाय नमः। ॐ महासिंहाय नमः। दिव्यसिंहाय नमः। महाबलसिंहाय महादेवाय नमः। ॐ सम्बलाय उग्रलोचन रौद्राय सर्वाधुराय नमः। ॐ श्रीमते नमः। योगान्तान्तविक्रमहरिये नमः। गोलालक्ष्मीं जयवर्धनं पञ्चावरब्रह्मणः गोलाय महाधनुष्याय प्राचीनन्दकं हिरण्यकटुं दैत्यं महाभद्रमहाभद्रमभद्रभद्रकराय ओम विकरानुव्रतं विश्वांतलोका अमीषाकृष्णवेदवन्तराय ओम दिव्यानन्दं ओम ओम श्री श्री कमले कमलालय श्री श्री महालक्ष्मी ओम भगवते नमः। ओम विपत्ते विद्या नमः। ओम सर्वपोदत्वं भोते ब्रह्माभ्यां ओम वाचेन पद्मान पद्मान स्वाहा ओम धन्य धन्य लक्ष्मीन पुष्कर भावये नित्य नित्यं ओम वसुधान्य कमलानुकान्त कामाक्षं ओम ओम दीप्ताय लोकशवनाशिन्य नमः। धर्मनिलयं पद्मां भोगमात्रं पद्मप्रियं पद्महस्तां पद्माक्षं पद्मधर्यं पद्मोपं पद्मोक्यं पद्मावप्रियं ओम। ओम इंद्रशेखरानो आह्लाद त्रिकालज्ञान संपन्नाय ओम भुवनेश्वर्यं श्री महालक्ष्मी देवता नानाविधं परिमलपत्र पुष्पार्पयामि। ओम रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय सीताय पतये नमः। आपदामं श्रीरामं भोजो भोजो नमाम्यहम्। ओम श्रीं राम राम रामाय नमः। ओम रामभद्राय रामचंद्राय नमः। ओम शाश्वताय नमः। ओम राजीवलोचनां श्रीमतीं राजेन्द्र गंगा जानकीवल्लभचेत्रं जितामित्रं जगद्रं ओम विश्वामित्रं रामदानं शरणदानं वायुपुत्रं पाप्यं सत्यवाजेवं सत्यविक्रम सत्यव्रतं उदयनं सुधानदासं कौशल्यां गणपशेखं विराधवद्गणितां दशग्रीवां जातकतारकान्तरं वेदान्तं वेदात्म्यं गौरवस्वेषं दुरिन्द्रियं त्रिमूर्तिं त्रिगुणात्म्यं त्रिलोकात्म्यं पुण्यदात्रेण लोकरक्षणं दण्डकान्यर्थं हर्याणं वरप्रदानं जितेन्द्रियं तत्प्रदायकं जितामित्रं वृक्षवानन्दं चित्रवसमाश्रयं जयन्त्रान् भगवान् माया मातृ महादेव महावती महादेव महावती सर्वदेवतां सौम्यां महायोगिनं मौरं सुग्रीवेक्षितराजकुत्यानं सुदर्शनाशनं आदिपुरुषं परपुरुषं महापुरुषं बुद्धोदंगा सर्वं लोकां राघवानन्दं विरोधात् मोहमान मायं जन्मं महादेवाभिषेकं श्यामानन्दराय ओम सूरायुधवन उग्रं प्रवेश्य विज्ञेयं जरा मनोविदं विमित्रात्मं ओम विश्वित्रात्मदाय ओम महादेव ओम ओम सर्वं ब्रह्मात्मने नमः। परज्योतिषं निर्गुणां परस्मै ज्योतिषं परस्मै धाम्य पदाय प्राप्य भीषण वाराय ओम वाराय ओम सर्वदेवात्मना परस्मै नमः। श्री सीता रामचंद्र देवता नानाविधं परिमलपत्र पुष्पा संज्ञां भोगमाश्रापयामि। वनस्पतिर्वेदे नाना इंद्रसमितमासे वायुर्भोगमाश्रापयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। ओम भोगस्वासदये भद्रं ज्योतिर्यामि। अमृतं स्वासिं देवता नमः। नन्दचक्राय गुरुवाक्यां ओम महेश्वराय निवेदयामि निवेदयामि अष्टप्रक्षालयामि क्रियां क्रियां नमः। ताम्बूलार्थे क्रियामि तां क्रियामि यदनिकादि नमः। अभिभ्रयस्याम श्री महादेव देवता नमः। आनंद कर्पूरमंगलनीराजनं दर्शयामि रक्षणान्तर्यामि सर्वं। ओम तत्पुरुषाय ज्योत्य आदौ नारायण ज्योत्य आदौ महादेवे विष्णु ज्योत्य आदौ वज्रगदीष्ण नारायण ज्योत्य आदौ दासुते सीतावतन्नो रामेन्द्र ज्योत्य आदौ जनक उद्यनापत्य धन्नसीता ज्योत्य आदौ ओम दासज्ञे राम धन्नलक्ष्मी ज्योत्य आदौ आञ्जनेयाय ज्योत्य आदौ सूर्यपुत्रं ज्योत्य आदौ ईशान सर्वविज्ञानामीश्वर सर्वभूतानां ब्रह्मात्माश्वमे असुनद्वे देवताभ्यं प्रणमयामि आगोप्रियामि पुनः पूजादिक्रियां क्रियामि यस्य सिद्धाग्रामोपदिक्रिं न्यूनकुम्भोन्पन्यात्मन्तरीन भक्तेन परमेश्वरीं यत्त्वयित्वात्मसि महद्वे देवता प्रियामि एतत्फलं परमेश्वरी अर्पणं सर्वमन्तो भवन्तो अस्मान् समालक्ष्मे देवता सम्पूर्णाम् अनुग्रहप्रसादितस्वन्तो भवन्तो। श्री महालक्ष्मीपुराणाय शुभं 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 सत्यासन्त वेदवान श्रीरामायणं हरिः ओम्। आगम्य प्राणायाम्यागम्याम् ॐ केशवाय स्वाहा। ॐ नारायणाय स्वाहा, माधवाय स्वाहा, अश्वपक्षाय ॐ गोविन्दाय नमः। ॐ मत्सूदनाय नमः, ॐ त्रिविक्रमभावनं श्रीधराय नमः। ॐ ऋषिकेशनाभाय नमः, ॐ रावणवासुदेवाय नमः। ॐ नारसिंहाय नमः, श्रीकृष्णब्रह्मणे नमो नमः। आद्य गुरुप्रसंकृतं दिने दिने श्री भगवान् स्वामी देवता संपूर्ण अनुग्रह। श्री भगवान स्वामी देवता संपूर्ण अनुग्रह देवता। आवारयामि प्रियामि पादयोः पद्मप्रियामि असुभ्यं खेप्यामि। ॐ श्री भगवद्गीताभ्यो नमः। ॐ अस्य श्रीप्रात्यमं तस्याम् अथो ऋषीम् अनुसुन्दरं संयुद्भावेन योगः। ॐ अर्थोद्धानमुष्टाभ्यां नमः। ॐ महागणाधिपतये नमः। ॐ ॐ शान्ति शान्ति शान्तिः। श्री भगवद्गीताभ्यां मालां अनुञ्जान्तस्नानम्। ॐ आप्याय स्वसमेवे विश्वस्वस्वन्ते श्री भगवद्गीताभ्यां। ॐ दरिद्राग्नो कारशविष्णुरसस्वाजनं सुरगुणं काकरदं प्रणायुं शितार्षदं श्री भगवान् देवताभ्यां क्षीरप्रियर्थं धन्यामि। ॐ मधुवातरताय आज्ञापयामि। ॐ सुप्रदेवी भूतात्मापन्त्रेण श्री भगवद्गीताभ्यां आज्ञापयामि। मधुवातरताय मधोक्षरतुमश्रीं श्री भगवद्गीताभ्यां आज्ञापयामि। ॐ स्वादु श्री भगवद्गीताभ्यां शरणं। ॐ नमो भगवते रुद्राय। ॐ नमो नमस्ते रुद्रमणिं नमस्ते तन्मने बाहुभ्यां ते नमः। याते शिवतमाशिवं बभूवते शिवा शरभ्याय हृदयाद्रव्यां याते शिवानं कर्कोटापापकाशिनीं दयानस्तनवायन्तमयागताविचाग्रीं यां विश्वं गिरितन्तस्य विश्वस्तवीं शिवां गिरिततां कुर्मां ते प्रसञ्जगतं शिवेन वत्सात्वा वृषाच्च वदामसि यथमृतं अद्यवजदक्तात्मदेव्योऽक्षगम् अहिंसर्वाजुम्भैं सर्वाकाशयन्यहम् असौ यस्ताम्रम् अरुणोऽग्निसुत्रहम् एते वाग्रुद्राग्रदीक्षितदस्रवेषाभिभेम् असत्पत्नीवग्रीवं लोहिताम् उदैनं गोपान्तराज्यहम् उदैनं विश्वाभूतदृष्टं व्यात्महम् नमो सुनीलग्रीवाय सहस्राक्षाय मेषेम् अधो ये सत्त्वानां तेभ्यो नमः। ब्रह्मचुर्योराटियोर्जां यत्रायवपाम् अदसहस्राक्षतेषुदेन् विशेषविद्यानामुखास्मृताभवान् विद्यन्तं प्रपद्यनं शिल्पवाणात्मकान् अनेकन्नस्येषु याते हेतिर्विश्वस्य बभूवदेरहं तयास्मान् विष्णुदक्षाभ्यां नमः विष्णवे उपाभ्यां नमः बाहुभ्यां हृदये नमस्ते सुभगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय कालात्रयग्रन्थाय विष्णुजय हृदयेश्वराय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये नमो नमो विश्वेभ्यो पदे नमो नमो सत्पिञ्जराय श्रीमदेवतीनां पदे नमो नमो बभूषाय विद्यार्थिनीनां पदे नमो नमो विघ्ने पुष्टानां पदे नमो नमो भुवसेक्षेत्रां पदे नमो नमो रुद्राक्षेत्राणां पदे नमो नमो सूताय देवनानां पदे नमो नमो रोहिणां पदे नमो नमो मन्त्रेवैक्षाणां पदे नमो नमो भुवन्देवतेन पदे सप्तनामदे नमः। नमः सहमानाय व्याधिनां पदे नमो नमो पूर्वैषिणे सेनानां पदे नमो नमो शिबिरं ईशतस्कराणां पदे नमो जयते साधूनां पदे नमो पदे रुद्रादिभ्यो नमो नमो श्रीमद्भगवन्तानां पदे श्रीगिरिजानां पदे नमो नमो भवाय च रुद्राय च नमो अग्र्याय नमो ज्येष्ठाय नमः आशुषेण नमो दुर्गाय नमः कुप्याय अरोमरणं सोमाय प्रेक्षेभ्यर्गेशेभ्यो नमः शम्भवे नमः नमः सीताय उपाध्याय नमः हिरण्याय प्रपद्याय नमो घोषाय नमो पदैयाय निवेशाय नमो नमो उम्याय सौम्याय कन्याय नमः भगुरमाणिनाभ्येभ्यो नमो कृष्णकेभ्यो नमो कृष्णकेभ्यो द्राव्यं स्फैतिं येषां कुषाणामेषां मृगुनामाभेर्मारुमिं यातेर्विश्वादमश्वाश्वादेशीं शिवाश्वैदेवीं इमां गोमुद्राक्षकम्पिने क्षेत्रं यथा न द्विपदेशं युक्तेषु यच्चयोश्चौर्देवतम् मानव महान्तमानक्षतमानक्षतं मानवपदेकरन्मोदमात्रं प्रियं दृशं मानस्वजने मानाश्मानवोष्मानस्वक्षं वीरान् मानवद्रवायुतमन्ते नमसायते आराध्ये गोमुनिग्ने क्षेत्वेदस्मस्ते देशं रक्षायै वेदा अद्भुतां श्रुतिस्तदङ्गतसदं विवाहमुद्यन्तं राजरत्नेन परिणोजस्येश्वरमदगायोऽहम् अवस्थिरामृतश्रमेकस्वैतनेव्यं मेघश्रमशिवतमश्मनसुमना भवान् परमे वृक्षाय सन्निधात्मसामृतिं विकिरितकवितमस्य सुभवन् यास्य सहस्रेत्योनिवसदं सहस्रसवैतेहं तासामीशं पराचिनापापतिं सहस्रदशैतमुन्यां तेषां सन्मागमसीम् अस्ति नवेते चत्वारीं नीलग्रीवाशतिघण्टा शर्वालक्ष्माधराः नीलग्रीवाशतिघण्टादिमुद्राक्षराः ये उत्सर्गणा नीलग्रीवात्रोहिताः ये भूतानां ज्ञानकपत्रः यन्ये विद्यन्ति ये पदान्तक्षेरविद्यापदः ये तीर्थं श्रीरावन्तशङ्करः ये एतावन्तशभोजाश्रें येषां स्नातन्मानमसें नमो द्रेभ्यो ये पृथिव्यां ये दक्षिणदेशां प्रियं भगं विदामि सुगन्धिं पुष्टिवर्धनं पूर्वानन्दनां यो रुद्रो रत्नो यो एते सहस्रवेदं भाषां स्वाहा स्वाहा प्राणानां रुद्रामाशान्तयं एनान्याप्यस्वं नमो रुद्राय वाहिं राजों एकादशमे ओम दक्षिण योरावि महेगासं विज्ञाय धार्मिकते देवी स्वस्त्रस्महं ओम शांति शांति शांति। ओम भद्राशम्यं भद्रं पश्येमाक्षविद्यप्राणं श्रीरङ्गे विषेमध्ये स्वस्ति इन्द्रवृष्टवाहं स्वस्ति न पूषा विश्वेदाहं स्वस्ति न साक्षुष्णीं स्वस्तिदातों। ओम शांति शांति शांति। श्री भवानी देवताभ्यां क्रियामि स्नानान्तरं उद्भानं क्रियामि। ओम भूर्भुवस्सुवः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनां मृत्योर्मुक्षीयमामृतात्। श्री भवानी देवताभ्यो नमः। ओम भूर्भुवस्सुवः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनां मृत्योर्मुक्षीयमामृतात्। श्री भगवान् देवताभ्यो नमः। भस्मविलेपयामि। गन्धद्वारां द्वादशां च पुष्टां करिषणीयेम् ईश्वरेकं सर्वभूतानां तां लोकप्रियस्यं। श्री भवानी देवताभ्यो नमः। श्रीगन्धान् धारयामि। गन्धस्योपरि अलङ्करणार्थे अक्षरं क्रियामि पुष्पासु क्रियामि। इदं त्रिशागैः बिल्वपत्रैश्च शिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकविभूषिवार्पणम्। उमया सह देवेशं वामनं नन्दिशङ्करम् उच्यते सर्वपापेभ्यो एकबिल्वशिवार्पणम्। एकं च बिल्वपत्रैश्च कोटियज्ञफलं लभेत् महादेवेश पूजार्थम् एकबिल्वशिवार्पणम्। श्री भवानी देवताभ्यो नमः। ओम शिवाय नमः। ओम महेश्वराय नमः। ओम शंभवे नमः। ओम पिनाकिने नमः। ओम शेखराय नमः। ओम वामदेवाय नमः। ओम विरूपाक्षाय नमः। ओम कपत्ने नमः। ओम निरोहिताय नमः। ओम शंकराय नमः। ओम शूलपाणये नमः। ओम खट्वाङ्गिने नमः। ओम विष्णुवल्लभाय नमः। ओम श्रीविष्णाय नमः। ओम अंबिकानाथाय नमः। ओम श्रीकण्ठाय नमः। ओम भक्तवत्सलाय नमः। ओम भवाय नमः। ओम शर्वाय नमः। ओम पशुपतये नमः। ओम रुद्राय नमः। ओम भूतपते नमः। ओम सानवे नमः। ओम महिर्भुजाय नमः। ओम दिगंबराय नमः। ओम अष्टमूर्तये नमः। ओम अनेकात्मने नमः। ओम सात्विकाय नमः। ओम शुद्धविग्रहाय नमः। ओम शाश्वताय नमः। ओम खंडपर्शवे नमः। ओम अजाय नमः। ओम पाशविमोचकाय नमः। ओम मृडाय नमः। ओम पशुपतये नमः। ओम देवाय नमः। ओम महादेवाय नमः। ओम अव्ययाय नमः ओम हरये नमः ओम कोशदन्तपते नमः ओम अव्यग्राय नमः ओम दक्षात्वरहराय नमः ओम हराय नमः ओम भगनेत्रविदे नमः ओम अव्यक्ताय नमः ओम सहस्राक्षाय नमः ओम सहस्रपादे नमः ओम अपूर्वदाय नमः ओम अनंताय नमः ओम तारकाय नमः ओम परमेश्वराय नमः ओम परब्रह्मणे नमः श्री भगवान स्वामी देवताभ्यो नमः। नानाविधं परिमलवत्र पुष्पात्मयामि धूपमाग्रापयामि वनस्पतिर्वेद्ये नानागन्धेषुमिदम् आदेवदेवानां धूपोऽयं दृश्यतं धूपमाग्रापयामि। साक्षात् प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरं समर्पयामि नैवेद्यं ददाति। ॐ ॐ निवेदयामि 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 स्वप्रक्षालयामि पादौ प्रक्षालयामि मनोन्मः ताम्बूलार्थे समर्पयामि ताम्बूलमार्पयामि अधमङ्गलनीराजनं ॐ श्रीभवन्देवताभ्यमाङ्गलकोरमङ्गलनीराजनं रक्षां धारयामि करोमि। हर नमः पार्वतीपतये हर महादेव हर। ॐ सद्यो जातं प्रत्यं देवी नमः भवे वेदभवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलञ्जनाय नमः बलविबलाय नमः अघोरेभ्यो घोरेभ्यो घोरभूतेभ्यो सर्वेभ्यो नमस्तेभ्यः तत्पुरुषाय वक्रतुण्डाय धीमहि तन्नो दन्तज्योतिरात् तत्पुरुषाय महादेवाय धीमहि तन्नो दन्तज्योतिरात् वात्यायरभ्येण उमा धीमहि तन्नो दन्तज्योतिरात् भास्कराय तन्नो ज्योतिरात् ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्मब्रह्मायोनि असदायुर्वेदेवताभ्यं पुष्पाञ्जलिं आत्मवृक्षामि पुनः पूजादृश्यामि यस्य पूजानामं करो पूजाक्रियादिभ्यो एतत्परं परमेष्मानस्य गोत्रमानस्य व्यापारितस्वन्तो भवन्तु सत्यासन्मानसयामाहम्। शुभगं शुभं शुभगं शुभं शुभं शुभम्। क्षमाहेश्वरी प्राणीया चरवंशपावनकरी।